हरिः ओम् अम्बे अम्बिकें बालिके न मानयति कश्चन स्वस्त्य शवकाः सुभद्रिकां पीलवासिनीम् दुर्गे स्मृता हरसिवेतिमशेषजन्तु स्वस्ते स्मृतामतिमतीव शुभान् ददासि दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरुवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायंकाले चरणकमलेभ्यो नमः। दिव्यचन्दनं समर्पयामि त्वाङ्गन्धर्वा अखनौ स्वामीन्द्रस्त्वां बृहस्पतिः त्वामुखदे सोमोराराभ्यवान्यक्ष्मा दमुच्यत चन्दनं समर्पयामि चन्दनस्योपरि अक्षदाम् अक्षन्नमेमदान्दैशवप्रिया अधूखत अस्तोखत स्वभानवो विप्राणविष्ठयामति जोजान्विन्द्रते हरि चन्दनस्योपरि अक्षदान् समर्पयामि अहिरिव भोगैः पर्जेति वा भुञ्जाया हेतिं वरिबाधमानः हस्तग्नोऽप्यशवापयूनान् विद्वान् पुमान् पुमाग्गुसंवरिपातु विश्वतः हरिद्रा कुङ्कुमाक्त सकल सौभाग्यमङ्गलद्रव्याणि समर्पयामि अहिरि ओम् ओखदीः प्रतिबोधध्वं मुखभवतीः प्रसूवरीः अश्वा इव सजित्वरीर्विरुधः पार इष्णवाः ऋतुकालोद्भवानि पुष्पाणि समर्पयामि सायंकाले नैवेद्यं निवेदयामि।